नमामीश्वरं सच्चिदानन्दरूपं लसत्कुण्डलं गोकुले व्रजमानं यशोदाभियो लोकनाथवमानं परमृष्टमत्यन्ततो धृत्यभूम्या हृदन्तं मुहुर्नेत्रं युग्मं मृजन्तं कराम्भोजयुग्मेन शातन्तनेत्रम् श्वासकाम्बत्रिरेखान्तखण्डा स्थितग्रैव दामोदरां भक्तिपदम् इति दृक्स्वलीलाभेरानन्दकुण्डे स्वघोषं निमज्जन्तम् अख्यापयन्तम् तदीयेषिताग्नेषु भक्तर्षितत्वं पुनः प्रेमकस्तां शतावृत्ति वन्दे वरं देवमोक्षं न मोक्षावधिं वा न चन्यं प्रणेहं वा ऋषदपीहा इदं देवपूर्णाथ गोपालबाला सदा मे मनस्याविरस्तां किमन्ये इदं ते मुखाम्भोजमध्यान्तनीलै वृत्तं कुण्डले स्निग्धरक्ताश्च गोप्या मोहश्चम्बितां बिम्बरक्ताधरं मे मनस्याविरास्तं मानं लक्षलाभै नमो देव दामोदरानन्द विष्णो प्रसीद प्रभो दुःखजलाभिमग्नम् कृपादृष्टिदृष्ट्यादिदीनां पतानो गणानेश मामग्नामेधाक्षि दृश्या कुबेरात्मजौ बद्धा मूर्त्यैव यद्वत् त्वया मोचितो भक्ति भजौ कृतौ च